गुरुवाष्टकम् शरीरान् स्वरूपान् तथा वा कलत्रम् रसश्चारुचित्रं धनुर्वेणुतुल्यम् मनस्येन लग्नं गुरोराद्रिपद्मे ततः किं ततः किं ततः किं ततः किं कलत्रं धनं पौत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्विजातं मनस्येन लग्नं गुरोराद्रिपद्मे ततः किं ततः किं ततः किं ततः किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिपद्या सुपद्या करोति मनस्येन लग्नं गुरोराद्रिपद्मे ततः किं ततः किं ततः किं ततः किं विदेशे सुमान्या स्वदेशे सुधन्या सदाचारवृत्ते सुमत्तो न चान्यः मनस्येन लग्नं गुरोराद्रिपद्मे ततः किं ततः किं ततः किं ततः किं क्षमामण्डले वो बहुपालवन्दे सदा सेवितं यस्य पादारविन्दं मनस्येन लग्नं गुरोराद्रिपद्मे ततः किं ततः किं ततः किं ततः किं यशो मे गतं दीक्षुदानप्रतापा जगद्वस्तु सर्वं गणेशप्रसादात् मनस्येन लग्नं गुरोराद्रिपद्मे ततः किं ततः किं ततः किं ततः किं न भोगेन योगेन वा वाजिराजो न कांसामुखेनैव वित्तेषु चित्तं मनस्येन लग्नं गुरोराद्रिपद्मे ततः किं ततः किं ततः किं ततः किं